श्रीस्वामी समर्थ जय जय स्वामी समर्थ, समर्थ ओम श्री व्यंकटेशाय नम स्वतःचं घर विवाह समस्या संतती समस्या अशा सर्व समस्यांचं निवारण करणारं तसंच आपल्या सर्व मनोकामना पूर्ण करणारं श्री व्यंकटेश स्तोत्राचं व्रत मद्यपान मांसाहार टाळून ब्रह्मचर्य पाळून श्री किंवा पुरुष कोणीही तीन सलग रात्री रात्री बारा वाजता शुचिरभूत होऊन स्नान करून श्री स्तोत्राची एकवीस आवर्तने पठन करावीत नक्कीच आपल्या मनोकामना पूर्ण होतील व्यंकटेशो वासुदेव प्रद्युमनोमित विक्रम संकर्षण अनिरुद्धशेषाद्रीपतिरेव जनार्दन पद्मनाभो व्यंकटाचलवासिन सृष्टिकर्ता जगन्नाथो माधव भक्तवत्सलहा गोविंदो गोपती कृष्ण केशवोगरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रिः पतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादिनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः अच्युतानन्दगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः विक्रमह सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधो भक्तवत्सलः गोविन्दो केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वेस्तु तो हरी श्री नरसिंह महासिंह सूत्रकार पुरातन रनाथो महाभर्ता मधुरपुरशोत्तम चोलपुत्र प्रियशा ब्रह्मादीना वरप्रदनिधिसूता भयकृत भयनाशन श्रीराम राम भद्रश्चंधकमोचक भूतावासो गिरावास श्रीनिवासश्रियः पतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्री महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः अच्युतानन्तगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधो भक्तवत्सलः गोविन्दो केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्री नरसिंह महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीयः पतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंह महासिंहसूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः पतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीः पतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधव भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवोगरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंह श्रीनरसिंहमहासिंहसूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियः पतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः नोमितविक्रमः अनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंहसूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः अच्युतानन्दगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वेस्तु तो हरी ही। श्री नरसिंह महासिंह सूत्रकार पुरातन रनाथो महाभर्ता मधुरपुरशोत्तम चोलपुत्र प्रियशा ब्रह्मादीना सर्वभूतानां भयकृत भयनाशन श्रीरामो राम भद्रश्चंधकमोचक भूतावासो गिरावास श्रीनिवासश्रियः पतिः अच्युतानन्दगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंहसूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः अच्युतानन्तगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधो भक्तवत्सलः गोविन्दो केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंह महासिंहसूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीः अच्युतानन्दगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधो भक्तवत्सलः गोविन्दो गोपतिकृष्णकेशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंहसूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः अच्युतानन्दगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवैकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णकेशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वेस्तु तो हरी ही। श्री नरसिंह महासिंह सूत्रकार पुरातन रनाथो महाभर्ता मधुरपुरशोत्तम चोलपुत्र प्रियशा ब्रह्मादीना वरप्रदनिस्वूता भयकृत भयनाशन श्रीराम राम भद्रश्चंधकमोचक भूतावासो गिरावास श्रीनिवास श्री अच्युतानन्दगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधो भक्तवत्सलः गोविन्दो कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंहसूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः अच्युतानन्दगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधो भक्तवत्सलः गोविन्दो केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः देवस्तु तो हरी ही। श्री नरसिंह महासिंह सूत्रकार पुरातन रनाथो महाभर्ता मधुरपुरशोत्तम चोलपुत्र प्रियशा ब्रह्मादीना वरप्रदनिधिसूता भयकृत भयनाशन श्रीराम राम भद्रश्चंधकमोचक भूतावासो गिरावास श्रीनिवास श्री अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः अच्युतानन्दगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णकेशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः देवस्तु तो हरी श्री नरसिंह महासिंह सूत्रकार पुरातन रनाथो महाभर्ता मधुरपुरशोत्तम चोलपुत्र प्रियशा ब्रह्मादीना वरप्रदनिधिसूता भयकृत भयनाशन श्रीरामो राम भद्रश्चैकमोचक भूतावासो गिरावास श्रीनिवास श्रीपति अच्युतानन्दगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधो भक्तवत्सलः गोविन्दो कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः अच्युतानन्तगोविन्दो विष्णुर्वैङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्री नरसिंह महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरपुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीः पतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोऽनिरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधव भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अदोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंहसूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रीपतिः पतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णो रमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्दिष्टतमं लोके तत्तत् प्राप्नोत्यसंशयः ऐश्वर्यं राजसन्मानम् भुक्तिमुक्तिफलप्रदं विष्णोर्लोकेकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यं सर्व प्रदं नृणां सर्वमङ्गलकारकं मायाविपरमानन्द त्यक्त्वा वैकुण्ठमुत्ततं स्वामी पुष्करिणीतिरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदा इने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः श्रीकृष्णार्पणमस्तु श्री स्वामी समर्थ महाराज की जय